नमस्तु। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे भुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दन पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदि कैवर्तकः केशव पाराशर्यवचः सरोजममलं गीतार्थगन्तोत्कटं नानाख्यानगकेसरं हरिकथां सम्बोधना बोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदां भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणः। देवाय तस्मै नमः। देवाय तस्मै नमः। ॐ नमो भगवते वासुदेवाय। श्रीकृष्णाय वयं नमः। ॐ नमो भगवते वासुदेवाय। श्रीकृष्णाय परब्रह्मणे नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। वयं गतवर्गे
एकत्रिंशत् श्लोकपर्यन्तं पठितवन्तः। अधुना एकादशः अध्यायः 32 श्लोकस्य अध्ययनं कुर्मः। प्रथमं श्लोकस्य उच्चारणं पठामः, तदनन्तरम् अर्थविषये अन्वयविषये सर्वं चिन्तनं कुर्मः। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये अवस्थिता प्रत्यनीकेषु योधाः। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये अवस्थिता प्रत्यनीकेषु योधाः। येव स्थिता प्रत्यनीकेषु योधाः। मिलित्वा वदामः। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वां न भविष्यन्ति सर्वे येव स्थिता प्रत्यनीकेषु योधाः। पदच्छेदः। कालः अस्मि, कालोऽस्मि, लोकक्षयकृत् प्रवृद्धः, लोकक्षयकृत् प्रवृद्धः, लोकान् समाहर्तुमिह प्रवृत्तः, लोकान् समाहर्तुम् इह प्रवृत्तः, लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि, ऋते अपि, त्वां न भविष्यन्ति सर्वे येव स्थिता, ये अवस्थिताः प्रत्यनीकेषु योधाः। एतावन्ति पदानि सन्ति। कालः अस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुम् इह प्रवृत्तः। ऋते अपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनीकेषु योधाः। इदानीं पदार्थः। कालः इत्युक्ते समयः इत्यर्थः। अस्मि इत्युक्ते भवामि, अहं भवामि, अहमस्मि। तमपुरुषप्रयोगः अस्ति। भगवान् स्वयं वदति यत् लोकक्षयकृत्, लोकक्षयं तस्य कारणभूतः, लोकविनाशकः, लोकस्य सम्पूर्णलयस्य कारणीभूतः। प्रवृद्धः, तदर्थं
वर्धितः तदर्थं ब्रह्मितः इत्युक्ते तदर्थम् एव सः प्रवृद्धः अस्ति। लोकान् इत्युक्ते एतानि भुवनानि समाहर्तुं समापयितुम् अथवा उपसंहर्तुम् इह अत्र प्रवृत्तः व्यापृतः तस्मिन् कार्ये निमग्नः लीनः तदर्थं व्यापृतः इत्यर्थः। ऋते अपि त्वां विना अपि ऋते इत्युक्ते विना त्वां विना अपि भवन्तं विना अपि तत् कार्यं तु भविष्यति तदेव भविष्यन्ति न भविष्यन्ति न स्थास्यन्ति इत्युक्ते न भविष्यन्ति न भवति भवान् न कृतवान् इति चिन्तयतु तदापि एतत् सर्वं न भविष्यन्ति एतानि वस्तूनि अत्र अवशिष्टानि न भविष्यन्ति। सर्वे ते सकलाः सर्वमपि अवस्थिताः अत्र उपस्थिताः सर्वे अपि प्रत्यनीकेषु परसैन्येषु ये योधाः ये योद्धारः सन्ति अत्र युद्ध सन्दर्भे वदति इति कारणेन अर्जुनस्य समीपं सः बोधयति भगवान् बोधयति किं बोधयति शत्रुसैन्ये ये सन्ति परसैन्येषु प्रत्यनीके परसैन्ये अन्यसैन्ये शत्रुसैन्ये ये सन्ति ये योद्धाः तत्र ये योद्धारः सन्ति ते सर्वे तुम विना अपि भवतः सान्निध्यं विना अपि भवान् युद्धं न करोति चेदपि ते सर्वे न स्थास्यन्ति ते सर्वे न भविष्यन्ति इत्यर्थः। इदानीं श्लोकं पठित्वा पश्यतु कथम् अर्थावगमनं भवति इति। लोकोऽस्मि कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनीकेषु योधाः। अर्जुनं सम्यक् बोधयति। अन्वयं पश्यामः। लोकक्षयकृत् प्रवृद्धः कालः अस्मि। भगवान् किं वदति अहं कः अस्मि इति वदति। लोकक्षयकृत् प्रवृद्धः इदानीम् अधुना भवतः पुरतः विद्यमानः अहं कीदृशः अस्मि मम कीदृशी शक्ति अत्र अधुना कार्यं करोति। संपूर्णम् अधुना नाशयति संपूर्णम् इदानीं लयं कारयति। संहारशक्तिः इदानीं मयि अस्ति मम संहारशक्तिः इदानीं कार्यं करिष्यति। भवान् अधुना तदेव द्रष्टुम् उद्युक्तः भवतु। लोकान् समाहर्तुम् इह प्रवृत्तः। किमर्थम् अहम् इदानीम् अत्र प्रारम्भं करोमि किं कार्यम् इदानीं भविष्यति अत्र समग्रम् अपि समाहर्तुं सर्वमपि लये स्थापयितुम् अहम् इदानीं प्रवृत्तः अस्मि। तदेव इदानीं मम कार्यमस्ति। सृष्टिः अपि स्थितिः अपि संहारः अपि ममैव शक्तिः इति भगवान् सम्यक् बोधयति। तस्मात् अधुना मम संहारशक्तिः इदानीं भवान् पश्यति। त्वां ऋते प्रत्यनीकेषु ये अवस्थिताः योधाः सर्वे अपि न भविष्यन्ति। त्वां ऋते अपि भवन्तं विना एव
शत्रुसैन्ये अथवा भवतः पुरतः विद्यमान सैन्ये ये अवस्थिताः सन्ति, ये उपस्थिताः सन्ति, ये तत्र तिष्ठन्ति, ते योद्धारः सर्वे अपि इदानीं किं भविष्यन्ति? ते सर्वे न भविष्यन्ति। तेषां सर्वेषां कालः समाप्तः। ते सर्वे अधुना संहारताण्डवे ते सर्वे अपि समापिताः भवन्ति। भवतः आवश्यकता एव वस्तुतया नास्ति। भवान् करोति, कर्तृत्वं भवतः उपरि नास्ति। भवान् न चिन्तयतु भवान् एव करोति इति न चिन्तयतु। अहं करोमि इति विचिन्त्य न करोतु। एतत् सर्वं ममैव भिन्न भिन्न शक्तिः अस्ति। अधुना संहारशक्तिः अस्ति इति कारणेन सर्वमपि मयि इदानीमेव लयं प्राप्स्यति। अधुनैव सर्वेषां समापनं भविष्यति। तदर्थं भवतः सान्निध्यस्यापि आवश्यकता नास्ति, भवतः प्रयत्नस्य आवश्यकता नास्ति। तत्सर्वम् अहं पूर्वमेव कृतवान्। एतत् सर्वं पूर्वनिश्चितमस्ति। एतत् सर्वं भवितव्यमेव अत्र भविष्यति, अन्यत् किमपि न भवति। भवतः कारणेन अथवा भवान् करोति अथवा कर्तृत्वं स्वस्मिन् आरोप्य भवान् न चिन्तयतु भवान् एव एतान् सर्वान् मारयति इति न चिन्तयतु इत्यादि वचनैः भगवान् अर्जुनस्य अन्तरङ्गे विद्यमान कोप तापातिकं यदस्ति अथवा दुःखं संतापं कष्टं तत्सर्वं निवारयति। एतावत् पर्यन्तम् अर्जुनेन किं किं पृष्टं तस्य सर्वस्य उत्तररूपेण भगवान् वदति, भवान् एकमेव कार्यं करोतु, कर्तृत्वं स्वस्मिन् भवान् न आरोपयतु। भवान् तावत् करोति चेत् पर्याप्तम्, अन्यत् सर्वम् अपि अत्र सम्भवति। एतत् सर्वम् अत्र पूर्वमेव अभवत् इत्यपि भगवान् बोधयति। अहं कः अस्मि इति वदति, तदर्थं भगवान् कालः अस्मि, समयः इति यदस्ति तद् अहमेव अस्मि। अस्मिन् समये एतद् भवितव्यम्, अस्मिन् समये एतद् न भवितव्यम् इति केन निश्चयः क्रियते? मया एव निश्चयः क्रियते। तस्मात् समयः इति यदस्ति, टैम् इति यदस्ति तद् अहमेव अस्मि इत्युक्ते का अर्थः? कालः एव अहमस्मि। तस्मादेव वर्तमान काले अथवा भविष्यत् काले अथवा भूतकाले सर्वं चिन्तनं कस्य चलति? अस्मत् सदृश सामान्य जनानाम्, अर्जुन सदृश जनानां चलति। भगवान् एव स्वयं कालः अस्ति। तस्मात् भगवतः पुरतः भूतमपि नास्ति, वर्तमानमपि नास्ति, भविष्यदपि नास्ति। अथवा अस्ति चेत् एकमेव अस्ति, वर्तमानमेव अस्ति। तस्मात् भूतकाले आसीत्, भविष्यत्काले भविष्यति इत्यादि प्रयोगः एव तत्र न सम्भवति। तत्र केवलम् अस्ति, अस्मि इत्यादि प्रयोगः एव भवति। अहम् अस्मि अधुना, तत्रैव सर्वमपि अस्ति। अहमेव समयः अस्मि, अहमेव स्थानमस्मि, टैम् एंड स्पेस, एतत् सर्वमपि अहमेव अस्मि। तस्मात् मत्तः भिन्नम् अन्यत् किमपि अस्मिन् प्रपञ्चे नास्ति इति भगवान् स्पष्टतया अर्जुनं बोधयति। पश्यतु, अहं सर्वान् लोकान् संहर्तुं प्रवृद्धः कालः अस्मि। अहं कः अस्मि? अहमेव कालः अस्मि। अहं किमर्थं प्रवृद्धः? सर्वान् लोकान् संहर्तुं, सर्वं मयि लयं प्रापयितुमेव अहम् उद्भूतः अस्मि। तस्मात् सर्वमपि लयं प्राप्नोति एव। तस्मिन् कार्ये
भवान् किमपि करोति इति नास्ति। भवान् एतान् सर्वान् मारितवान् इति तस्य कर्तृत्वम् अहं कृतवान् इति भवान् न चिन्तयतु। भवान् तत् कार्यं न स्वीकरोतु। प्रतिपक्षसैन्येषु इत्युक्ते यद् भवतः पुरतः भवतः शत्रुपक्षे भवतः अभिमुखं ये तिष्ठन्ति, भवतः प्रतिपक्षे ये ये सन्ति, के सन्ति तत्र भीष्मद्रोणप्रभृतयः, ते सर्वे अपि योद्धारः तत्र सन्ति किल, तान् त्वं न मारयसि। भवान् कष्टं विना अस्मिन् कार्ये भवान् स्वं योजयतु, कारणं भवान् एतान् न मारयति, त्वं न मारयसि चेदपि अवश्यं मया ते मारिताः। कारणं किम्? अहं पूर्वमेव एतान् सर्वान् मारितवान्। मम गणनायाम् एते सर्वे समाप्ताः। तस्मात् भवान् तत् कार्यं न करोति, तस्मात् सधैर्यं सन्तोषेण आनन्देन भवतः कार्ये भवान् प्रवृत्तः भवतु इति भगवान् अर्जुनं बोधयति। ईदृशं धैर्यम् अर्जुनाय भगवान् ददाति इति पश्यतु। अर्जुनस्य मनसि केषां विषये संशयः आसीत्, तेषां नामानि अपि शाङ्करभाष्ये भगवता उक्तमस्ति। अग्रिमश्लोके अत्रापि अस्ति, श्लोके अपि भवति। अत्र पश्यतु, वयं पश्यामः शाङ्करभाष्ये किं वदति इति पश्यामः। कालः अस्मि लोकक्षयकृत् लोकानां क्षयं करोति इति लोकक्षयकृत्। पश्यतु, भगवान् वदति कालोऽस्मि, तस्य अर्थः अथवा भाष्यं कथं दत्तमस्ति? कालः अस्मि, अहं कालः अस्मि इति भगवान् वदति। कालः अस्मि। अनन्तरं लोकक्षयकृत् इति अस्ति, तस्य भाष्यमस्ति लोकानां क्षयं करोति इति लोकक्षयकृत्। प्रवृद्धो इति अस्ति, वृद्धिं गतः। अनन्तरं प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः इति अस्ति। किमर्थं प्रवृद्धः अस्ति? किमर्थं वृद्धिं प्राप्तवान्? किमर्थं वृद्धिं गतः? यदर्थं प्रवृद्धः तत् शृणु। भगवान् शृणोतु। किमर्थं भगवान् इदानीं प्रवृद्धः अस्ति? लोकान् समाहर्तुं संहर्तुम् इह अस्मिन् काले प्रवृत्तः। ऋते अपि विना, भवन्तं विना अपि, ऋते अपि विना, त्वां विना अपि न भविष्यन्ति। के न भविष्यन्ति इति वदति? भीष्मद्रोणकर्णप्रभृतयः सर्वे। येभ्यः तव आशंका वर्तते, ये अवस्थिताः प्रत्यनीकेषु अनीकम् इत्युक्ते किम् इति वदति? अनीकमनीकं प्रति प्रत्यनीकेषु। अनीकम् इति एकैक क्रमः, सैन्यस्य एकैक विभागः, एकैक अनीकम्, एकैक अनीकं प्रति अनीकेषु, प्रत्यनीकेषु, प्रतिपक्षभूतेषु, प्रतिपक्ष अनीकेषु योधाः, ये योद्धारः। यस्मात् एवं तेन कारणेन भवता किं करणीयम् इति भवति। ते सर्वे न भविष्यन्ति। भवान् किमपि न करोति चेदपि ते सर्वे न भविष्यन्ति। भीष्मः अपि न भवति, द्रोणः अपि न भवति, कर्णः अपि न भवति। सर्वे अपि अधुनैव समापिताः भवन्ति। किमस्ति भाष्ये इति एकवारमपि पठामि। कालः अस्मि लोकक्षयकृत् लोकानां क्षयं करोति इति लोकक्षयकृत्। प्रवृद्धो वृद्धिं गतः यदर्थं प्रवृद्धः तत् शृणु। लोकान् समाहर्तुं संहर्तुम् इह अस्मिन् काले प्रवृत्तः। ऋते अपि विना अपि त्वां न भविष्यन्ति।
वृते अपि त्वां न भविष्यन्ति भीष्मद्रोणकर्णप्रभृतयः सर्वे येभ्यः तव आशंका ये अवस्थिताः प्रत्यनीकेषु अनीकमनीकं प्रति प्रत्यनीकेषु प्रतिपक्षभूतेषु अनीकेषु योधाः योद्धारः यस्मात् एवम् इति तस्य शाङ्करभाष्यम् अस्ति। इत्युक्ते भगवान् किमर्थम् इदानीं प्रवृद्धः इति वदति? लोकस्य सम्पूर्ण समापनार्थं नाशं कर्तुम् एव लयं कारयितुमेव शक्तिं प्राप्य महत् शक्तिं प्राप्य कीदृशरूपेण मया इदानीम् अवतारः क्रियते? कालरूपेण। किमर्थम् एषा महाशक्तिः अस्ति? भवान् शृणोतु। लोकस्य संहारार्थं तस्मिन् प्रक्रियायाम् एव अहम् इदानीं प्रवृत्तः अस्मि। अनन्तरम् अर्जुनस्य समीपं वदति, भवान् नास्ति चेदपि भवतः प्रयत्नं विना एव भीष्मः, द्रोणः, कर्णः एतान् सर्वान्, इत्युक्ते भवतः अन्तरङ्गे ये भ्रमोत्पादकाः सन्ति, आशङ्कां ये जनितवन्तः, ते सर्वे अपि ये अनीकमनीकं प्रति सैन्यस्य एकैक विंग मध्ये, सैन्यस्य एकैक विभागे ये तिष्ठन्ति, ते सर्वे अपि, इत्युक्ते प्रतिपक्ष अनीकेषु शत्रुसैन्यस्य प्रत्येकम् अनीकेषु ये तिष्ठन्ति, ये तत्र सिद्धाः सन्ति, योद्धारः सन्ति, युद्धं कर्तुं सिद्धाः ये सन्ति, ये प्रवृत्ताः सन्ति, तान् सर्वान् अपि इदानीमेव अहं नाशयामि। कीदृशशक्ति मम? सः कालशक्त्या, कालस्य यवनिकायां ते सर्वे अपि इदानीं समाप्तिं प्रति गच्छन्ति। भवान् किमपि तत्र न करोति। किमर्थं भवान् चिन्ताकुलः अस्ति इति भगवान् अर्जुनस्य समीपं पृच्छति। अत्र पश्यतु, अर्जुनं भवान् कार्यं न करोतु इति न बोधयति। भवान् करोतु, किन्तु भवान् तस्य कर्तृत्वं न स्वीकरोतु इत्येव बोधयति। तद् अस्माभिः सम्यक् चिन्तनीयम्। अहं करोमि इति भावः तत्र न स्वीकरणीयः। कार्यं यदा भवतः पुरतः कर्म आगतः अस्ति, तस्मिन् कर्मणि भवान् सम्पूर्णतया रतः भवतु। कर्म भवान् करोतु, किन्तु कर्तृत्वं भवतः उपरि भवान् न स्थापयतु। अहं करिष्यामि अथवा अहं करोमि इति न स्वीकरोतु। एतत् सर्वमपि अत्र कालस्य एका शक्तिः अस्ति, संहारशक्तिः। तस्मिन्नेव एतत् सर्वं चलति इति भवान् अवगच्छतु। भवन्तं विना अपि एतत् सर्वमपि अत्र भविष्यति। भवतः प्रयत्नस्यैव आवश्यकता अत्र नास्ति। तथापि एतेषां भवतः शत्रुपक्षे ये तिष्ठन्ति, ते सर्वे अपि मृताः इत्येव भवान् चिन्तयतु। भवान् करिष्यति इति कर्तृत्वं विना कर्मणि भवान् निरतः भवतु, तदा भवतः कर्मबन्धनं न भविष्यति। कर्मबन्धनात् भवान् मुक्तः भवति। तस्मिन् सन्दर्भे भवान् पूर्ण स्वातन्त्र्यं, भवान् मोक्षं प्राप्स्यति इति भगवान् अग्रिमश्लोकेषु बोधयति। अत्र किं करणीयम् इति स्पष्टतया स्वस्य भक्तस्य कृते भगवान् उपदेशं ददाति। भवतः अन्तरङ्गे, भवतः मनसि
किञ्चिदपि संशयस्य आवश्यकता नास्ति। वयम् अस्मिन् लोके यदा कार्याणि कुर्मः वयं कदाचित् चिन्तयामः अहम् एतत् करोमि इति। किन्तु वयमपि किञ्चित् निरीक्षणं कुर्मः चेत् किञ्चित् तस्मिन् सन्दर्भे ध्याननिमग्नाः भवामः चेत् चिन्तनं कुर्मः चेत् वयम् अवगन्तुं शक्नुमः वयं न कृतवन्तः चेदपि तानि कार्याणि समये एव सम्भवन्ति। न केवलं वयं कृतवन्तः इति कारणेन तानि कार्याणि अभवन् इति न चिन्तनीयम्। कार्याणि तु समये समये कालस्य एका शक्तिः अस्ति, तदनुसृतं भगवतः शक्त्या ईश्वर निश्चयेन इति सर्वं वयं वदामः किल। भगवतः चिन्तनानुसृतं तस्य निश्चयानुसृतं तत् सर्वमपि भविष्यति। किन्तु तत्र अस्माभिः कथं भवितव्यं, मम द्वारा अहं तत्र एक कारणीभूतः जातः, कारणम् अहम् अस्मि, तदर्थम् अहमेक उपकरणरूपेण तत्र भवामि। तस्य पृष्ठतः विद्यमान शक्तिः, सा शक्तिः नास्ति चेत् तद् भविष्यति वा? तद् न भविष्यति। कदाचित् वयं चिन्तयामः एकां शाकां स्वीकृत्य, एक वेजिटेबल किमपि स्वीकृत्य, एक भिण्डीं स्वीकृत्य वयं कर्तनं कुर्मः इति चिन्तयतु। छुरिका स्वयं चिन्तयति वा अहमेव कर्तयामि इति? छुरिका चिन्तनं करोति वा? छुरिका न कर्तनं करोति। छुरिकायां कर्तनम् इति कर्तनस्य एका शक्तिः अस्ति। तस्याः शक्तेः उपयोगेन तस्य पृष्ठतः एकः एव तत् कार्यं साधयति किल। छुरिका इति उपकरणमेव, तत्र कर्तनम् इति कार्यम् अन्यः करोति। छुरिका स्वयं न तस्य फलं न स्वीकरोति, तस्य फलं यः करोति तस्य उपरि गच्छति। छुरिका तु किं करोति? तस्य कर्तव्यं, तस्य धर्मः कः अस्ति? तीक्ष्णता इति एका शक्तिः अस्ति। तया तीक्ष्णतया छुरिका तस्य कर्तव्यस्य पालनं करोति। एवमेव वयं सर्वेपि कालशक्त्या एकैकस्मिन् सन्दर्भे एकैकस्मिन् समये किं किं भवितव्यं तद् भवत्येव। कदाचित् अस्माकं मनसि संशयः भवति, भगवान् एवं संहारमपि करोति वा, करुणामयः अस्ति भगवान् इति वयं पठामः। तदनन्तरं सर्वान् मारयति अथवा सर्वमपि सर्वस्यापि लयं कारयति। चिन्तयतु, एकैकस्यापि एकैक उपयोगः अस्ति, एकैकस्यापि एकैकधर्मः अथवा प्रयोजनमस्ति। तदनन्तरं तद् तिष्ठति चेत् तत् प्रयोजनरहितमस्ति इति केवलं न, नाशाय अपि भवति। यत्किमपि वयं स्वीकर्तुं शक्नुमः, उपकरणानि, तस्य तीक्ष्णता नास्ति इति चिन्तयतु। छुरिकायाः वा कुठारस्य वा अथवा यत्किमपि उपकरणं कर्तयितुं वयं कुर्मः, कर्तरी वा, तस्य तीक्ष्णतायाः नाशः भवति चेत् कालान्तरे तस्य तीक्ष्णतायाः नाशः भवति चेत् पुनः तस्य उपयोगः भवति वा? न भवति। तस्मात् तस्मिन् सन्दर्भे तस्य नाशः करणीयः। तस्य नाशं कृत्वा ततः नूतनस्य उत्पादनं करणीयम्। एवमेव अस्माकं शरीरमपि, मनुष्याणां शरीरमपि एवमेव। भीष्मः भवतु, भीमः भवतु, अर्जुनः भवतु, कोऽपि भवतु, सर्वेषां
जन्मोद्देशः अस्ति। तदनन्तरं कार्यकरणानन्तरं तेषां लयः भवेत्। नो चेत् तत् प्रपञ्चे तस्य स्थितिः अनावश्यकं भवति। तादृशी प्रवृत्तिः न भवेत् इति कारणेन सर्वदापि कालानन्तरं तस्य नाशः इति, संहारः इति, लयः इति अत्यन्तं मुख्यमस्ति। यदा सृष्टिः इति शक्तिः अस्ति तदा वयं सर्वे सन्तोषम् अनुभवामः। एकः शिशुः यदा जन्म प्राप्नोति तदा सर्वे अपि आनन्दम् अनुभवन्ति। यदा शिशुः शैशवतः कौमारं प्रति गच्छति तदा शैशवस्य तत्र मरणं सम्भवति। शैशवस्य त्यागं विना, शैशवस्य समापनं विना तेन कौमारं स्वीकर्तुं शक्नोति वा? न शक्नोति। शैशवस्य त्यागतः एव कौमारस्य उद्भवः भवति। कौमारस्य त्यागतः एव यौवनस्य उद्भवः भवति। यौवनस्य त्यागतः एव वार्धक्यस्य जन्म भवति। वार्धक्यसन्दर्भे एतस्य शरीरस्य त्यागतः एव अन्य शरीरस्य स्वीकरणं भविष्यति। एतदेकं चक्रमस्ति किल। एकस्थानतः आरम्भं करोति शिशुः, किशोरः, इत्युक्ते शिशुः, कौमारम्, अनन्तरं यौवनं, वार्धक्यं, पुनः अपि पुनरपि जननं, पुनरपि मरणं, पुनरपि जननी जठरे शयनम्, एवं पुनः पुनः आवृत्तिः भवति। तस्मिन् कार्ये किमर्थं भवान् दुःखम् अनुभवति? भीष्मः भवतु अथवा द्रोणः भवतु, कर्णः भवतु, इत्युक्ते आचार्यः भवतु, पिता भवतु, कोऽपि भवतु, बन्धुः भवतु, यत्किमपि भवतु, तेषां समापनं तु निश्चयेन भवति। भवान् करोति इत्यपि भवान् न चिन्तयतु। भवान् करोति इति चिन्तयति चेत् भवतः उपरि कर्तृत्वम् आगच्छति। अहं करिष्यामि इति भावः भवतः अन्तरङ्गे अस्ति चेत् कर्तृत्वं भवति। ततः पुनः कर्म, कर्मफलं, तस्य अनुभवः सर्वं भविष्यति। तस्मात् गीतायाः यत् मूलमस्ति तद् अर्जुनं विभिन्नरीत्या भगवान् बोधयति। भवान् न करोति इत्येव भवान् चिन्तयतु। कर्तृत्वमेव भवतः उपरि न स्थापयतु। एते सर्वे पूर्वमेव मम कालशक्त्या, कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे। भवन्तं विना एव एते सर्वे अत्र न भविष्यन्ति। ये अवस्थिताः प्रत्यनीकेषु योधाः, ये कार्यं कर्तुं, युद्धं कर्तुं योद्धारः ये आगतवन्तः, प्रत्यनीकेषु ये तिष्ठन्ति, प्रतिपक्षे ये तिष्ठन्ति, ते सर्वे अपि पूर्वमेव मया समापिताः। तस्मात् सधैर्यं भवान् भवतः कर्मणि निरतः भवतु, कर्मतः प्रतिगमनं न करोतु इत्येव भगवान् अस्मिन् श्लोके अर्जुनं बोधयति। एतद् अस्माभिः स्पष्टं चिन्तनीयं। निष्कर्म इत्युक्ते कर्म न करोमि इति स्थानं प्रति मनः न गच्छेत्। अहं न करिष्यामि एतत् सर्वम् इति न। एतत् सर्वमपि अत्र कालस्य एका क्रीडा अस्ति। तस्मात् एतत् सर्वं भवति एव। कर्तृत्वं विना भवान् भवतः उपरि भगवता निश्चितं यदस्ति, यत् कर्म भवतः उपरि
आपतितमस्ति तत् कर्म भवान् कर्मनिर्वहणं करोतु इत्येव अस्मिन् श्लोके भगवान् बोधयति। अस्माभिः भगवता कीदृशं धैर्यं प्रयच्छति इत्येव अस्माभिः द्रष्टव्यं। कार्यकरणार्थं कथम् अपि ततः प्रतिगमनं न करणीयं। कथं करणीयं कार्यं? फलाकाङ्क्षां विना, कर्तृत्वं विना कथं कार्यं कर्तुं शक्नोमि? सम्पूर्णसमर्पणभावेन, निरपवादसमर्पणभावेन कथम् अस्माकं जन्मसाफल्यं वयं प्राप्तुं शक्नुमः, कथं वयं कार्यं कर्तुं शक्नुमः इति सोपानशः भगवान् अस्माकम् अन्तरङ्गे संस्थापनं करोति। अग्रिम श्लोकं प्रति गच्छामः इति चिन्तयामि। 32तमश्लोकं वयम् इदानीं पठितवन्तः। तस्मात् अग्रिम श्लोकः अस्ति 33तमश्लोकः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। पुनः अपि पठामः। तस्मात् त्वम् उत्तिष्ठ, तस्मात् त्वम् उत्तिष्ठ, तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। पुनः अपि सर्वे मिलित्वा पठामः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। तस्य पदच्छेदः तस्मात् त्वमुत्तिष्ठ। कथं भवति? तस्मात् त्वम् उत्तिष्ठ। इदानीं सरलतया वयं पठितुं शक्नुमः। तस्मात् तेन कारणेन त्वं भवान् उत्तिष्ठ, उत्तिष्ठतु। यशो लभस्व, यशः लभस्व। कुतः यशः प्राप्स्यति तत् कार्यं करोतु। यशः भवान् प्राप्नोति। अनन्तरं किं प्राप्नोति? केवलं यशः वा न, जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। किं करणीयं? समृद्धं राज्यम्, उत्तमं भोगम्, उत्तमं राज्यं, भवान् उत्तम संपत् यदस्ति तत् सम्पूर्णं किं करणीयं? भुङ्क्ष्व, भवान् अनुभवतु, भवान् स्वीकरोतु। तदर्थं भवता किं करणीयं? शत्रून् जित्वा, भवतः ये शत्रवः सन्ति तान् भवान् मारयतु। प्रथमं भवतः शत्रवः यावत् कालपर्यन्तं भवन्ति तावत् कालपर्यन्तम् एतत् ऐश्वर्यम्, एतत् राज्यम्, एतत् धनम्, एतत् सम्पत् भवान् अनुभोक्तुं न शक्नोति। तस्मात् भवता किं करणीयं? भवता उत्तिष्ठ। भवान् निद्रां न करोतु, भवान् अलसः न भवतु। मया किमपि कर्तुं न शक्यते, मम कार्यं किमपि नास्ति, एतत् सर्वम् अहं कथं करोमि? एषः मम गुरुः अस्ति, एषः मम ज्येष्ठः अस्ति। एतादृश बन्धुत्व अथवा भिन्न भिन्न विभिन्न कार्याणि तत्र आरोप्य
स्वधर्मतः भवान् पलायनं करोति चेत् किमपि न, एतत् सर्वम् एवमेव सम्भवति। यद्यद् भवितव्यं तत् सर्वं भवत्येव। एतान् सर्वान् भवान् मारयितुं न इच्छति चेदपि एते सर्वे स्वयमेव मरणं प्राप्नुवन्ति। कारणं तेषाम् उपरि कालः प्रविष्टः अस्ति, समयः प्रविष्टः अस्ति, समयः समाप्तः तेषां। भवतः धर्मः अस्ति, भवतः पुरतः ते अधुना तिष्ठन्ति। भवतः कर्म किमस्ति तान् सर्वान् भवान् समाप्य अहङ्कारस्य अथवा कामस्य अत्याग्रहस्य सर्वस्यापि उपरि युद्धं कृत्वा भवान् तान् सर्वान् जित्वा भवान् किं भुङ्क्ष्वा इति वदति, राज्यं भुङ्क्ष्वा ऐश्वर्यं भवान् स्वीकरोतु, भवान् अनुभवतु। नो चेत् भवता एतस्य राज्यस्य, एतस्य ऐश्वर्यस्य, एतस्य सम्पत्, यत् धनं, यत् ऐश्वर्यं, यत् समृद्धि यदस्ति तद् भवान् भोक्तुं न शक्नोति। भोक्तव्यं चेत् भवता एव तस्य पृष्ठतः कार्यं करणीयम्। अधुना भवतः पुरतः आगत्य तत् सर्वं तिष्ठति। भवतः किञ्चित् प्रवृत्तः भवितव्यमस्ति। तस्मिन् सन्दर्भे भवान् प्रवृत्तिं विना, कर्म विना भवान् स्वकर्मतः स्वधर्मतः पृष्ठतः गत्वा पलायनं करोति चेत्, केनापि कारणेन भवान् पलायनं करोति चेत्, यत्किमपि भवान् तस्य पुरतः वदतु, अहं सन्यासं स्वीकरोमि इति वा, अहं धार्मिकं कार्यमेव करोमि इति वा, यत्किमपि वदतु, तत्सर्वं भवतः अन्तरङ्गतः न आगच्छति। भिन्न भिन्न विभिन्न कारणैः भवान् वदति। कदाचित् भीतिः स्यात्, कदाचित् अस्मिन् युद्धे एतान् सर्वान् मारयितुम् अहं शक्नोमि वा इति भीत्या स्यात्, अथवा तेषाम् उपरि विद्यमान अनुकम्पा स्यात्, अथवा ते सर्वे मम जनाः इति ममत्वं स्यात्। भिन्न भिन्न विभिन्न कारणैः तादृशं भवितुं शक्नोति। अस्माकं पुरतः अपि अस्माकं धर्मः यदा आगत्य तिष्ठति, मया एतत् कार्यं करणीयम् इति यदा भवति, युद्धसन्दर्भे युद्धार्थं युद्धक्षेत्रं गत्वा यदा युद्धं भविष्यति तस्मिन् सन्दर्भे पुरतः कार्यं यदा तिष्ठति तस्मिन् सन्दर्भे अस्माकं सर्वेषाम् अन्तरङ्गे एतादृश चाञ्चल्यं भवति। एतत् मया करणीयं वा, अथवा कर्तुं शक्यते वा, मया एव करणीयं वा, अथवा अन्येषां कार्यं खलु एतत्, अहं किमर्थं करोमि इत्यादि बहुविध चिन्तनानि अस्माकम् अन्तरङ्गे स्फुरितानि भवन्ति। भगवान् वदति, हे अर्जुन, भवान् अवगच्छतु, भवान् किमस्ति, निमित्तमात्रं भव सव्यसाचिन्। किं वदति भगवान्? मया एव एते निहताः पूर्वमेव एते सर्वे मया एव समापिताः। एते सर्वे निश्चयेन इतः गच्छन्ति, सर्वेषां कालः समाप्तः। भवान् किमस्ति तत्र? निमित्तम् अस्ति। तस्य पदस्य उत्तमचिन्तनम् अस्माभिः करणीयम्। वयं सर्वे अपि सर्वस्मिन् कार्ये अपि तादृशरीत्या भवामः चेत् कर्मबन्धम् इति अथवा कर्मबन्धनम् इति अस्माकम् उपरि न आगच्छति। कथं करणीयम् अस्माभिः? उपकरणत्वेन भवितव्यं। तत्र निमित्तमात्रम् अस्माभिः भवितव्यम्। अन्यत् सर्वमपि कार्यं तु तत्र भवत्येव। कर्तनसन्दर्भे यदा छुरिका अस्ति, अथवा भोजनसन्दर्भे यदा चमसः अस्ति, ते सर्वे उपकरणानि। लेखनसन्दर्भे यदा लेखनी अस्ति किल, लेखनी एकम् उपकरणमेव। लेखनी एव कवितां लिखति इति न, लेखनी एव कथां लिखति इति न, लेखनी एव लिखति किल, लेखनी एव लिखति। किन्तु
तस्य पृष्ठतः यः विचारः अस्ति, या शक्तिः अस्ति, सा शक्तिः एव तत् करोति। तत्र अहं केवलम् उपकरणत्वेन भवामि, अहं तत्र निमित्तमात्रं भवामि इति चिन्तनेन तस्मिन् कार्ये प्रवृत्तः भवतु इति भगवान् अर्जुनं बोधयति। पश्यामः पदानाम् अर्थः। तस्मात् त्वं, ततः हेतोः, तेन कारणेन, भवान्, त्वम् इत्युक्ते भवान्, उत्तिष्ठ, तदेव भगवतः आह्वानमस्ति। सज्जः भवतु भवान्, सिद्धः भवतु भवान्, शयनात् उत्तिष्ठतु भवान्, आलस्यं त्यजतु भवान्, जडत्वं त्यक्त्वा भवान् भवतः अन्तरङ्गे प्रवृत्तिम् आनयतु। अनन्तरं प्रवृत्तिः भवति चेत्, भवान् कार्यं करोति चेत्, भवान् सिद्धः भूत्वा प्रवृत्तः भवति चेत् किं भवति? यशः लभस्व, कीर्तिम् आप्नुहि, भवान् कीर्तिं प्राप्नोति इति वदति। जित्वा शत्रून्, सर्वान् शत्रून् भवान् जयं प्राप्नोति। जित्वा तान् सर्वान् अपि, सर्वान् अरीन्, सर्वान् शत्रून् जित्वा भुङ्क्ष्व अनुभवं करोतु। अनुभव, त्वम् अनुभव इति वदति। त्वं भुङ्क्ष्व, भवान् आस्वादयतु, भवान् स्वीकरोतु, भवान् अनुभवं करोतु, भवान् जीवने तत् सर्वम् अनुभूय भवान् तस्य रसास्वादनं करोतु। किं किं? राज्यं समृद्धं, राज्यं संपूर्णं, राज्यस्य आधिपत्यं, निष्कण्टकं राज्यं भवान् अनुभवतु इति वदति। मया एव एते। अनन्तरं द्वितीय भागे भगवान् वदति, पूर्वमेव मम माध्यमेन एव अहमेव एतान् सर्वान्, इमे निहताः, एतान् सर्वान् विनाशिताः, एतान् सर्वान् पूर्वमेव अहं विनाशितवान्। तस्मात् भवान् किमपि चिन्तनं न करोतु, भवान् करोति इत्यपि चिन्तनं न करोतु। कर्तृत्वं भवतः उपरि भवान् स्वयमेव न आरोपयतु। निमित्तमात्रं भव सव्यसाचिन्। निमित्तमात्रम् इत्युक्ते हितमात्रं, कारणमात्रं भवान् भव। सव्यसाचिन्, सव्येन हस्तेन अपि, शरप्रयोगे निपुणः इत्यर्थः। सव्यसाचिन् इत्युक्ते शरं गृहीत्वा सः तिष्ठति इत्युक्ते सः शरप्रयोगे, कर्मकरणे कुशलः अस्ति। सः कर्म सः कर्तुं शक्नोति इति भगवान् जानाति। एकैकस्य समीपे अपि सः तत् कार्यं कर्तुं शक्नोति इति ज्ञात्वा एव भगवान् तत् कार्यं ददाति। तस्मात् कर्म कर्तुम् अहं शक्नोमि वा, मम सामर्थ्यमस्ति वा, अहं तदर्थं निपुणः वा इत्यादि कार्याणि चिन्तनीयं नास्ति। तत्सर्वम् अस्ति चेदेव तदस्माकं कृते मिलति। तस्मात् सव्यसाचिन्, युद्धं कर्तुं सिद्धः, सव्येन सहितः हस्तः, तादृशः भवान् युद्धं कर्तुं निमित्तमात्रं भव। कारणीभूतः, कारणीभूतः इत्युक्ते कारणं भवान् न, भवान् तस्मिन् कार्ये भवान् प्रवृत्तः भवतु इति भगवान् तत्र वदति। पदार्थः एवमस्ति। अन्वयः सव्यसाचिन् कथमाह्वयति अर्जुनं? सव्यसाचिन्, तस्मात् त्वम् उत्तिष्ठ, भवान् तेन कारणेन, कारणमपि उक्तवान्, भवान् उत्तिष्ठ, भवान् सिद्धः भवतु। किमर्थं? यशः लभस्व, यत्र यशः मिलति तत् कार्यं करोतु। शत्रून् जित्वा समृद्धं राज्यं भुङ्क्ष्व, शत्रून् मारयित्वा भवान् समग्रं राज्यम् अनुभवतु। एते पूर्वं मया निहताः, एतान् सर्वान् अहं पूर्वमेव समापितवान्,
भवान् केवलं निमित्तमात्रं भव इति भगवान् वदति। एवं भवति तस्य अन्वयः। सामान्यः अर्थः तस्माद् हे अर्जुन त्वम् उत्तिष्ठ कीर्तिं प्राप्नुहि अरीन् विजित्य निष्कण्टकम् आधिपत्यम् अनुभव एते मया इतः पूर्वमेव निराशिताः विनाशिताः एतान् सर्वान् अहं समापितवान् अतः त्वं तु केवलं निमित्तमात्रं भव इति भगवान् वदति। शङ्करभाष्ये भगवता किम् उक्तम् इत्यपि दृष्ट्वा वयं समापयामः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। शंकर भगवत्पादैः एवमुच्यते तस्माद् त्वम् उत्तिष्ठ भीष्मद्रोण प्रभृतयः अतिरथाः अजेयाः देवैः अपि अर्जुनेन जिताः इति यशो लभस्व। पश्यतु भीष्मः द्रोणः भीष्मद्रोणप्रभृतयः अतिरथाः सन्ति ते तान् अर्जुनेन जिताः अर्जुनः तान् सर्वान् जितवान् इति भवान् कीर्तिं प्राप्नोति इति भगवान् वदति। एतादृश यशः लभस्व एतादृशरीत्या भवान् यशः प्राप्नोतु। यशः इत्युक्ते कुतः यशः भवति? एते के भीष्मः द्रोणः इत्यादि ये सन्ति ते देवैः अपि तान् पराजयितुं न शक्नुवन्ति तादृशाः ते। तान् अर्जुनः जितवान् इत्युक्ते निश्चयेन भवतः कीर्ति अधिकं भवति। तस्मात् तादृशकीर्तिं तादृशः यशः लभस्व। केवलं पुण्यैः तत् प्राप्यते। केवलं पुण्यकारणेन एव तत् प्राप्तुं शक्नोति। जित्वा कान् जित्वा? शत्रून्। के शत्रवः? दुर्योधनप्रभृतीन् भुङ्क्ष्व राज्यं समृद्धम्। एकैकस्य पराजयं करोति चेत् कारयति चेत् किं मिलति इति वदति। द्रोणः भीष्मः इत्यादि जनान् भवान् समापयति चेत् देवैः अपि कर्तुं न शक्यते तादृशकार्यं भवान् कृतवान् इति यशः भवान् प्राप्नोति इति आचार्यैः सूच्यते। अनन्तरं दुर्योधनप्रभृतयः सन्ति किल तान् भवान् दुर्योधन दुःशासन तादृशान् जनान् भवान् मारयति चेत् भवान् समृद्धं राज्यं भवान् प्राप्नोति। तद् भुङ्क्ष्व समृद्धं राज्यम् अकण्टकं राज्यं कष्ट किञ्चिदपि न भवति। अनन्तरं तादृशं राज्यं विरोधिनः एव न सन्ति तादृशराज्यं भवान् स्वीकरोतु। तस्य कारणमपि वदति मया एव एते निहताः निश्चयेन हताः प्राणैः वियोजिताः। एते सर्वे पूर्वमेव मया प्राणवियोजिताः। तेषां सर्वेषां प्राणान् अहं पूर्वमेव स्वीकृतवान्। समयः एव एतत् सर्वं स्वीकरोति इत्यर्थः। समयरूपेण भगवतः अन्तरङ्गे अथवा भगवतः एव का शक्तिः अस्ति सा शक्तिः समये समये एव तत् कार्यं करोति। तद् सर्वेषां प्राणान् स्वीकृताः। एते सर्वे इदानीमेव गच्छन्ति। प्राणैः वियोजिताः एते पूर्वमेव। भवान् केवलं किं करोतु? निमित्तमात्रं भव। त्वं हे सव्यसाचिन् सव्येन वामेन अपि हस्तेन शराणां क्षेपात् सव्यसाची। वामहस्तेन अपि वयं सर्वे दक्षिणहस्तेन एव सर्वदा कार्याणि कुर्मः किल। अर्जुनस्य सामर्थ्यमस्ति वामहस्तेन अपि सः कर्तुं शक्नोति। तादृश महापुरुषः अर्जुनः। तादृशः भवान् शराणां क्षेपात् सव्यसाची इति वामहस्तेन अपि भवान् कर्तुं शक्नोति इति सव्यसाची इति प्रसिद्धः भवान् अस्ति अर्जुनः।
तस्मात् हे अर्जुन उत्तिष्ठ, भवान् उत्तिष्ठतु, अनन्तरं प्राप्य वरान् निबोधत इति उपनिषत्सु सन्ति किल। भवान् ततः यशः यदस्ति तत् प्राप्नोतु इति उक्त्वा अद्यतन पठनम् अत्र समापयामः। अग्रिमश्लोकम् अग्रिमसप्ताहे वयं पश्यामः। सर्वेषां पादकमलयोः चरणकमलयोः नमस्कारान् संस्थाप्य विरमामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेषां प्रभातं शुभरात्रि च। धन्यवाद महोदय, प्रणमामि। प्रणमामि, धन्यवाद।